तर्हि सम्यक् संगतिर्न भविष्यति, अग्रे सम्यक् न भविष्यति। ओम धवल नरेन राजत चंद्रमध्ये निषण्णंकर धृतवरपाशं साभयं सांकुशं च अमृतवपुषक्मिन्दु क्षीरवर्णं त्रिनेत्रं प्रणमत सुरवन्द्यं मंशुसंवादयन्तं गलदमृतरसार्द्रं चन्द्रभग्न्यरगनेत्रं स्वकरकलितमुद्रा वेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे। दिवाकर महाभाग, संक्रांति पुण्यकालम् इदानीं चलति, समाप्तं वा? संक्रांति पुण्यकालम मध्याह्न कालादनन्तरम्। अच्छा, मध्याह्ने एकादशवादनात् अग्रे सम्पूर्णं चलिष्यति यावत् सूर्यास्तं, सूर्यास्तं यावत् श्वः पर्यन्तम्। अस्य पुण्यकालं कियत् अवधि भवति? अग्रिमदिनेपि प्रातः 6:00 अच्छा, श्योर जी। अच्छा, जिज्ञासाधिकरणं भवतां पुरतः ग्रन्थः वर्तते? ग्रन्थः नास्ति स्वामीचरण। सर्ववेदान्तसारश्च सौरभास्वादमोदिनाम् आर्याणां शिवनिष्ठानां भाष्यमेतत् महानिधिः इत्यस्य विवेचनं यः जातम्। जी। इदानीं जिज्ञासाधिकरणस्य प्रथमसूत्रस्य जिज्ञासाधिकरणस्य उपोद्घातः अद्य भविष्यति। तत्र शास्त्रारम्भहेतुः इति निरूपयन् प्रतिपादयन् सर्वादौ वादिपक्षम् उपन्यस्यते, वादिपक्षः उपन्यस्यते, ननु इदं शास्त्रं नारम्भणीयम्। अस्य शास्त्रस्य श्रीकण्ठभाष्ये अर्थात् ब्रह्मसूत्रस्य आरम्भः न सुसङ्गतम्। कथम्? अत्र चिकीर्षितस्य वेदान्तविचारस्य सकलवेदविचारार्थं प्रवृत्तेन धर्ममीमांसाशास्त्रेण सिद्धत्वात्। अत्र यः वेदान्तविचारः अस्मिन् ग्रन्थे वर्तते तस्य वेदानां सकलवेदविचारार्थं तस्य यतो हि धर्ममीमांसाशास्त्रं सकलवेदार्थविचारः धर्ममीमांसाशास्त्रेण क्रियते, अतएव अस्मिन्नपि वेदविचारः अस्मिन्नपि तस्मिन्नेव शास्त्रे धर्ममीमांसायामेव अन्तर्भावः अस्य वेदविचारस्य। अतएव पृथकारम्भः न समीचीनम्। जी। पृथगारम्भः न समीचीनम्। पृथक् समारम्भः न समीचीनम्। न च तत्र धर्मपरस्यैव वेदभागस्य विचारो वृत्तो न कृत्स्नस्य अथातो धर्मजिज्ञासा इति तदुपक्रमात् इति वाच्यम्।
तो यदि भवन्मते तत्र केवलं धर्मस्य एव विचारः, धर्मस्य जिज्ञासा एव तावत् तत्र वर्तते, अन्येषां नहि इति भवन्मतं स्यात् चेत् तत् नास्ति। यतोहि धर्मजिज्ञासा इति उपक्रमात् धर्मस्य एव विचारः तस्मिन् पूर्वमीमांसायां नास्ति। तत्रत्य अथात शब्दार्थपर्यालोचनतया तत्र कृत्स्नस्य वेदस्य विचारितस्य चिकीर्षित इत्यवधारणात्। तो मीमांसायाः प्रथमं सूत्रं वर्तते अथातो धर्मजिज्ञासा। जी तत्र अथानन्तरं यत् अतः इति पदं वर्तते, तत्र अतः इत्यनेन सर्वेषां त्रिकाण्डाशेष वेदस्य संपूर्णस्य कृत्स्नस्य वेदस्य विचारः तत्र चिकीर्षितम्। नारायण नारायण ये केवी कृष्णन् महाभागाः सन्ति किम्? भवान् पाठे न उपस्थितः, काचित् बाधा वर्तते? ओ शो अच्छा। तदुपक्रमादिति न वाच्यं। तत्रत्य अथात शब्दपर्यालोचनस्य कृष्णवेदविचारस्य चिकीर्षितम् इत्यवधारणात्। अर्थात् पूर्वमीमांसायामेव अशेषवेदस्य विचारः जायते, उत्तरमीमांसायाः आरम्भः न सुसङ्गतः। तत्र हि अथशब्देन कृत्स्नस्वाध्यायाध्ययनानन्तर्यं कर्तव्यस्य विचारस्य उच्यते। आनन्तर्ये किम्? अथशब्दस्य कृत्स्नस्वाध्यायाध्ययनानन्तर्यं। कृत्स्नं नाम वेदाङ्गोपेतं, वेदाङ्गोपेतस्य वेदस्य अध्ययनानन्तरम् एवं क्रियते। जी यदि तस्य कृत्स्नस्य वेदस्य विचारः तदैव कृत्स्नस्य स्वाध्यायस्य अध्ययनपूर्वं पूर्ववृत्तम् अवेक्ष्यत इति, तदा आनन्तर्यवचनम् उपपद्यते। कृत्स्नस्य स्वाध्यायस्य विवक्षितार्थतायाः तस्मिन् साध्ये हेतुत्वं च तदैव उपपद्यते। सम्पूर्णं वेदस्य विचारः कृत्स्नस्य स्वाध्यायनम् इति पूर्ववृत्तम् अवेक्ष्यत। कृत्स्नस्य वेदस्य स्वाध्यायं, तत्र कृत्स्ने त्रिकाण्डाशेषस्य ग्रहणं भवति एकस्मिन् पक्षे, अपरे पक्षे तु आम्नायस्य क्रियार्थत्वात् अनर्थक्यं तदर्थानाम् इति कृत्वा ब्रह्ममीमांसायाः कश्चित् प्रयोजनम् एव नास्ति, शास्त्रारम्भहेतुः एव नास्ति। यदि तत्र कृत्स्नस्य स्वाध्यायस्य विवक्षितार्थितायाः तस्मिन् साध्ये हेतुत्वं च तदैव उपपद्यते। अतो यथा चतुर्गृहीतानि याज्यानि भवन्ति, अत्र अस्मिन् वाक्ये अत्र उदाहरणं दीयते। चतुर्गृहीतानि याज्यानि भवन्ति, न हि अत्र अनुयाजा युज्यन्ते। ये याज्यानि भवन्ति, चतुर्गृहीत याज्यानि भवन्ति यज्ञाः, तेषु अनुयाज्याः न भवन्ति। मीमांसकानां कश्चित् मत उदाहरणं दीयते इति आतिथ्याप्रकरणगतेन वाक्येन आतिथ्यायामेव औपभृताष्टगृहीतव्यवच्छेदे औपभृत अष्टग्रही अस्मिन् व्यवच्छेदे क्रियमाणे अनुयाजाभावरूप हेतु साधारण्यात् अन्यत्रापि तो यतोहि आतिथ्या इति प्रकरणे अस्मिन् प्रकरणे अनुयाजानां निषेधः वर्तते। तद्वद् इष्टान्तरेपि अनुयाजानाम् अभावः प्रमितः। तत्र एवम् अनुमीयते यत्र अन्यत्रापि, अन्यत्र नाम अन्यत्र नाम येषाम् औपभृताष्टगृहीत व्यवच्छेदे क्रियमाणे अनुयाजाभावरूप हेतु साधारण्यात् अत्रापि यत्र इष्ट्यन्तरे अनुयाजानाम् अभावः प्रमितः तत्र सर्वत्रापि स सिद्ध्यति।
तो तत्र केवलं चतुर्गृहीतानि याजानि भवन्ति न हि अत्र अनुयाजा युज्यन्ते इति केवलम् अत्रैव प्रसङ्गे नास्ति। जी यथा वा एकः उदाहरणं, यथा वा क्षितिमात्रं निर्दिश्य सकर्तृकत्वे साध्यमानेऽपि कार्यत्व हेतु साधारण्याद् अन्यत्रापि यत्र अंकुरादौ कार्यत्वम् अनुसंहितमस्ति तत्र सर्वत्रापि तत् सिद्ध्यति। भूमिम् अवलोक्य तत्र भूमि कर्तृकत्वे साध्यमाने अंकुरादिप्ररोहः यत्र भवति कारणाद् अन्यत्रापि अंकुरादौ कार्यत्वम् अनुसंहितम् अस्ति तत्र सर्वत्र तत् सिद्ध्यति। यत्र यत्र भूमिम् अवलोक्यते तत्र तत्र यत्र अंकुराः बीजाः वप्तानि सन्ति तत्र अंकुराः प्ररूढाः इति तत्र सर्वत्र एव अनुमीयते। कार्यत्वम् अनुसंहितम् अस्ति तत्र सर्वत्रापि तत् सिद्ध्यति। सर्वत्र क्षितिमात्रं तथात्र धर्मजिज्ञासा इति विशिष्य प्रतिज्ञानेऽपि हेतुसाधा ये पूर्वपक्षः धर्मजिज्ञासा इति विशिष्य प्रतिज्ञानेऽपि हेतुसाधारण्यात् धर्मपरात् अन्यत्रापि वेदभागे विचारः कर्तव्यः इति सिद्ध्यति। अर्थात् अत्र केवलं धर्मजिज्ञासा इति पदे धर्ममात्रम् अत्र नाभिप्रेतं। सम्पूर्णस्य वेदस्य अपि वेदभागस्य धर्मपरात् अन्यत्रापि वेदभागे विचारः कर्तव्यः इति सिद्ध्यति। धर्मपर अन्यत्र वेदभागः किम्? उपनिषद आरण्यकादीनाम् अपि तत्र ग्रहणं भवति धर्मपदेन। किञ्च धर्मशब्दः धर्मसाधारण्येन अलौकिकश्रेयस्साधना मात्रौ आवीचीति मात्रवाची। जी ब्रह्मसाधारण्येन अलौकिकश्रेयस्साधनमात्रा वाची इति प्रतिज्ञापि साधारणी एव धर्मशब्दस्य। तो धर्म ब्रह्म साधारण्येन अलौकिक श्रेयस्साधन मात्र वाची इति प्रतिज्ञा साधारण्यो। यथा ब्रह्म जिज्ञासायाः फलम् अपि अलौकिक श्रेयस्साधनं तद्वत् धर्मस्य अपि अलौकिक साधनत्वं। तो तर्हि धर्मपदेन ब्रह्मणः अपि ग्रहणं स्यात्, ब्रह्मविचारस्य अपि ग्रहणं स्यात्। अतएव अथ जिज्ञासादिकरणादीनां ग्रन्थारम्भः अनावश्यकम्। तस्य कार्यमात्र वाचित्वेपि कृतसाङ्गवेदाध्ययनस्य वेदार्थ एव जिज्ञासा औचित्यादत्रत्यं धर्मपदं वेदार्थमात्रोपलक्षणं पर्यवस्यति। तो तस्य धर्मस्य कार्यमात्रा वाचित्वेपि कृतसाङ्गवेदाध्ययनस्य अधीतवेदस्य वेदार्थ एव जिज्ञासा औचित्याद् अत्रत्यं धर्मपदं वेदमात्रोपलक्षणं पर्यवस्यति। अथातो धर्मजिज्ञासा इति पदेन यद् धर्मपदं वर्तते तत्र वेदार्थमात्र उपलक्षणे पर्यवस्यति। तु ग्रन्थारम्भः अनावश्यकम्। तस्य वेदार्थमात्रपरत्वेपि स्यात् चैकस्य ब्रह्मशब्दवत् इति न्यायेन चोदनालक्षणोऽर्थो धर्म इति द्वितीयसूत्रगत धर्मस्य अलौकिक श्रेय साधन कार्य परत्वोपपत्तेः चोदना शब्दस्य लिंगादियुक्त तदरहित वाक्य साधारण्येन प्राप्तिबाधरहितार्थवेद मात्र परत्वे चोदना शब्दस्य लिंगादियुक्त तदरहित वाक्य साधारण्येन प्राप्तिबाधरहित प्राप्ति बाधरहित अर्थक रहितार्थक वेद मात्र परत्वे द्वितीय सूत्रगतस्यापि धर्मशब्दस्य अलौकिक श्रेयस्साधन मात्र परत्वस्य वेदार्थ मात्र परत्वस्य वा उपपत्तेश्च। तो एतावता प्रथम सूत्रे यथातो धर्म जिज्ञासा, द्वितीय सूत्रे यद् धर्म इति पदम् अनुवृत्तं तत्र धर्म इत्यनेन संपूर्णं वेदजातस्य विचारः अस्मिन् पूर्वमीमांसायाम् एव तावत् जातं।
तो किमनेन ब्रह्म जिज्ञासा इत्यादि उत्तरमीमांसायाः आरम्भेन तस्मात् निर्विषयम् इदं शास्त्रं नारम्भणीयम् इत्याशङ्कां निराकुर्वन्नेव तो एतावता यत् शास्त्रारंभ हेतुः यत् यत् एभ्यः शास्त्रारंभ हेतुः यत् निवारितं तत्र स्वमतं स्थापयितुं सर्वादौ किं क्रियते एभ्यः शास्त्रानारम्भणीयं शास्त्रम् इति अस्मिन् यत् हेतुः दीयते तेषाम् आशंकां निराकुर्वन्नेव प्रथमसूत्र व्यावर्तनीय प्रयोजनाद्यभाव प्रयुक्त शास्त्र अनारंभ शंकायाः उत्थापनाय भूमिकामार्जयति इहेति। स्पष्टं भवति न वा? जी जी सर। तो शास्त्रारंभः एभ्यः मीमांसकैः उत्तरमीमांसायाः आरम्भः ग्रन्थारम्भः निष्प्रयोजनम् इति प्रतिपादितं। तत्र उदाहरणानि प्रस्तुतानि। तेभ्यः यत् एवं समर्थितं यत् धर्मजिज्ञासायाम् एव वेदविचारः पर्यवस्यते, पृथक् ब्रह्मविचारस्य कश्चित् आवश्यकता नास्ति। जी। इह औपनिषदी मीमांसा समारभ्यते। एतावता ये अस्माभिः व्याख्या यत् शिवार्कमणिः अपय्यदीक्षित महाभागस्य व्याख्या वर्तते। श्रीकण्ठाचार्य मते इह उपनिषदी मीमांसा समारभ्यते। जी। सूत्र संदर्भ ग्रंथ शास्त्रे औपनिषदि उपसमीपे परब्रह्मणो निषीदन्ति वरतन्त इत्युपनिषदो वेदान्त। अत्र अस्मिन् प्रकरणे उपनिषत् इति शब्दस्य बहुविधाः व्युत्पत्तयः नैरुक्तिकी, यौगिकी, लाक्षणिकी, नैका व्युत्पत्तयः प्रस्तूयन्ते। उपसमीपे परब्रह्मणो निषीदन्ति वर्तन्त इत्युपनिषदो वेदान्ताः। जी। इह औपनिषदी मीमांसा समारभ्यते। उपनिषद इति पदेन उपनिषदो वेदान्ताः। उपपूर्वकं परब्रह्मणो निषीदन्ति वर्तन्ते, ये शदलिरि आसनार्थ धातुः वर्तते। इत्युपनिषदो वेदान्ताः। ते हि साक्षात् परे ब्रह्मणि तात्पर्येण वर्तन्ते, न तु कर्मभागवत् तदा आराधनरूपयज्ञादि विधान द्वारा तत्सम्बन्धिनी। उपनिषदानां परमं तात्पर्यं किं वर्तते? परब्रह्म एव। कर्मभागस्य परमं तात्पर्यं भगवदाराधनं। जी। मीमांसा भगवदाराधनं नाम कर्मणा ईश्वर प्रसादनम् एव तावत् कर्मभागस्य प्रयोजनम् इति यावत् सर्वेभ्यः स्वीक्रियते। जी। कर्मभागस्य यथा केवलं किं वर्तते धर्म सर्व कर्मभागवत् तदाराधन यज्ञ विधानादिरूप यज्ञादिभिः तस्मिन् अर्थे तात्पर्यं वर्तते। तद्वत् ब्रह्म जिज्ञासाया उपनिषद् भागस्य वेदान्तानां तस्मिन् नास्ति, किन्तु ब्रह्मणः साक्षात् परे ब्रह्मणि तात्पर्येण वर्तते। साक्षात् परब्रह्म सर्वात्मभूतस्य ब्रह्मणः यद्वा ब्रह्मात्मैक्ये उपनिषदां तात्पर्यं वर्तते। जी। ते हि साक्षात् परे ब्रह्मणि तात्पर्येण तज्जातं तद्विषया मीमांसा तदर्थाभिधानोपयोगिनी योगी न्याय मथनात्मिका समारभ्यते भगवता बादरायणेन प्रस्तूयते। इह स्पष्ट औपनिषदि उपनिषदर्थः मीमांसितं। मीमांसा समारभ्यते। समारंभः समारभ्यते भगवता बादरायणेन प्रस्तूयते। उपनिषदिति सप्तम्यन्तपाठ्येऽपि अयमेव अर्थः। कैश्चित् व्याख्यातृभिः उपनिषदि इति सप्तम्यन्तं ह्रस्वं प्रोक्तम्। जी। तो तत्र सप्तम्यन्तेऽपि ईदृशः एव पाठः सुसङ्गतम्। यद्वा इह पर कर्मब्रह्मभागद्वयसमुदायात्मके वेदे उपनिषदभागः तत्र मीमांसा तदर्थनिर्णयोपयोगी न्यायग्रहण परसूत्र संदर्भात्मिका
समारभ्य इत्यर्थः। कर्म ब्रह्म परभागसमुदायात्मके वेदे, वेदे त्रिकाण्डाशेषे कर्मभागः ब्रह्मभागः परभागः, ब्रह्म पर जी भागद्वय समुदय, त्रिकाण्डाशेषे भागद्वय समुदय, तत्र कर्म उपासनायाः केचन कर्म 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 कर्मसु समुच्चयः कुर्वन्ति, कैश्चित् ब्रह्मणा समुच्चीयते। तो तत्र कर्म ब्रह्म एव, कर्मभागः भवति पूर्वमीमांसा, ब्रह्मभागः भवति उत्तरमीमांसा। भागद्वय समुदायात्मके वेदे य उपनिषदभागः तत्र मीमांसा तदर्थ निर्णयोपयोगी न्यायप्रधनपरसूत्र संदर्भात्मिका समारभ्यत इत्यर्थः। तत्र मीमांसा अत्र उभयोः ये पूर्वा कर्म ब्रह्म भागयोः समुच्चयम् इच्छन्ति तेषां मतमपि समाविष्टं, ये अनन्तर्यम् इच्छन्ति तेषां मतमपि समाविष्टं, ये केवलम् उत्तरमीमांसा, ये केवलं ब्रह्मभावं ब्रह्म एव इच्छन्ति, तस्मात् कर्म न कुर्वन्ति, कर्मणा बध्यते जन्तुः विद्यया च विमुच्यते, तस्मात् कर्म न कुर्वन्ति यतयः पारदर्शिनः। तत्र यतीनां ये विधिपूर्वकं सर्वकर्म परित्यागपूर्वकं ज्ञाननिष्ठया अवस्थातुम् इच्छन्ति तेषां मतम् अपि यत्र उल्लिखितं, किन्तु केचित्सु एव तत् साधारणं नास्ति, केषाञ्चित् एव विरलानां भवति, द्वित्राणां भवति, सर्वेषां न। जी तो ये समारभ्यत पूजित विचारवाची मीमांसा शब्दोऽत्र तदुपयोगी न्याय ग्रंथने ग्रथने अदर्श सूत्र संदर्भ रूपे शास्त्रे वा लक्षणया वर्तते। मीमांसा शब्दः औपनिषदी मीमांसा समारभ्यते। जी मीमांसा शब्दः तदुपयोगी न्यायग्रथने, उपनिषद सूत्राणाम् उपनिषद मंत्राणां यत् पौर्वापर्य न्यायतः श्रुति षड्लिंग आदि रीत्या न्यायग्रथने तदर्थ सूत्र संदर्भे शास्त्रे वा मीमांसा शब्दः लक्षणया वर्तते। मीमांसा नाम पूजित विचारः। जी केचित् एतावता मीमांसा शब्दस्य साधारणो अर्थः पूजित विचारः हि प्रसिद्धो अर्थः। इदानीं सांप्रदायिकः अर्थः अर्थात् शाङ्कराद्वैतमते भगवत्पूज्यपादानां मते उपनिषत् इति पदस्य यादृशो अर्थः भवति तम् उल्लिख्य तत् तस्य विवेचनं क्रियते। केचित् अर्थात् अद्वैतिनः, शाङ्कराद्वैतिनः, ब्रह्माद्वैतिनः उपनिपूर्वकं शदलिरिविशरणगत्यवसाधनेषु इति धातोः अवसाधनार्थ विषयात् क्विपि निष्पन्न उपनिषत् शब्दः साक्षात् संसार मूलस्य नितराम् अवसाधनेषु ब्रह्मविद्यासु एव प्रसिद्धः इति सोऽपि तत्साधनेषु वेदान्तेषु लक्षणया वर्तत इति वदन्ति। केषाञ्चित् मते उपनिषद् इति पदस्य शदलिरि गति विशरणगत्यवसाधनार्थक शदलिरि धातोः उप और नी पूर्वकम उपसर्ग पूर्वकम नी उपसर्ग पूर्वकम क्विप प्रत्ययान्तं यत् रूपं भवति तत् अपि साक्षात् उपनिषत् शब्दः एवं निष्पन्नः उपनिषत् शब्दः साक्षात् संसार मूलस्य नितराम् अवसादनीषु अवसादन अत्र अवसादनम् एव तावत् शदलिरि इति धातोः अर्थः स्वीकृतम्। ब्रह्मविद्यासु एव प्रसिद्धं यतो हि ब्रह्मविद्यया एव सर्वानर्थ निवृत्तिः परमानंद प्राप्तिश्च भवति। अतएव ब्रह्मविद्यासु एव प्रसिद्ध। अत्र विद्यासु इति बहुवचनम् आदरार्थं वा स्यात् यद्वा ब्रह्मविद्याया विद्यानां नानात्वे उपनिषद्भागे बहुविधा विद्याः सन्ति, तासाम् उपायभेदे नानात्वव्यपेक्षया ब्रह्मविद्यासु इति बहुवचनम् अस्ति। प्रसिद्धः इति सोऽपि तत्साधनेषु वेदान्तेषु लक्षणया वर्तत इति वदन्ति। यदाहुः प्रवृत्ति हेतु निःशेषास्तन्मूलोच्छेदकत्वतः यतो अवसादयेद् विद्या तस्मात् उपनिषत् भवेत्। ये संग्रह श्लोकः न जाने कुतस्मात् गृहीतं। ये संग्रह श्लोकः वर्तते प्रवृत्ति हेतु निःशेषः
तन्मूलोच्छेदकत्वतः। प्रवृत्ति हेतुः भवति अविद्या काम कर्म। जी अविद्यया कामः जन्यते, कामनया कर्म भवति, कर्मणा पुनः वासना जायते, तदनन्तरं पुनः कर्मसु ज्ञानेच्छा क्रिया इति त्रिदेभ्यः प्रेरितः जीवः जीवस्य प्रवृत्ति हेतुः भवति। अस्य निवृत्तिः कथं भवति? मूलस्य उच्छेदः कथं भवति? विद्यया। विद्यया जी कर्मणा बध्यते जन्तुः, विद्यया च विमुच्यते। तत्र प्रवृत्ति हेतु निःशेषास्तन्मूलोच्छेदकत्वतः यतो अवसादयेत् सर्वेषां प्रवृत्ति हेतूनां मूलम् उच्छेदयते विद्या। जी यतो अवसादयेत् विद्या तस्मात् उपनिषत् भवेत्। ये उपनिषद् इति पदस्य अन्यत्र काचित् तृतीया चतुर्थी वा व्युत्पत्तिः प्रस्तुतम्। यथोक्त विद्या बोधित्वाद् ग्रंथोपि तदभेदतः भवेत् उपनिषन्नाम्ना लाङ्गलं जीवनं यथा। लाङ्गलं किं भवति? हल्। देशभाषायां हल इति नामधेयः भवति। लाङ्गल् येन कृषिवलाः कर्षणादिकं कुर्वन्ति, जी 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 तो तस्य कृषिवलस्य जीविकाया हेतुत्वात् लाङ्गलं जीवनम् इति लोकरूढ्याः प्रसिद्धम्। तद्वद् तस्मिन् साहाय्यत्वेन विद्यायाः जनकत्वात् उपनिषद् विद्या नाम उपनिषत् ये ग्रन्थभरस्य अपि उपनिषद् इति नाम भवति। जी तस्मिन् पक्षे मोक्षसाधन विद्याया विद्यावाचकस्य उपनिषद शब्दस्य तत्साधनेषु वेदान्तेषु इव तद्विषये ब्रह्मणि अपि लक्षणया उपपत्तेः। तो उपनिषद शब्दस्य ये बृहदारण्यकस्य बृहदारण्यकभाष्ये प्रथमे परिच्छेदे अस्य व्युत्पत्तिः भवति। उपनिषद ब्रह्म, उपनिषद एव ब्रह्म विद्या। विद्या इति पदेन उपनिषदाम् एव ग्रहणं भवति। कथं भवति इति तत्र स्पष्टतया न लिखितं। यः तु उपनिषद नाम लाङ्गलं जीवनं यथा तस्मिन् पक्षे मोक्षसाधन विद्यायाः विद्यावाचकस्य उपनिषद शब्दस्य मोक्ष हेतुर्या विद्या भवति तस्य वाचकत्वात् तस्य वाचकस्य उपनिषद शब्दस्य तत्साधनेषु मोक्षसाधनेषु वेदान्तेषु इव तद्विषये ब्रह्मणि अपि लक्षणोपपत्तेः श्रुतोपनिषत् गत्या विधानात् च इति सूत्रं वर्तते। इति सूत्रोपगत सूत्रगत उपनिषत् पदस्य भाष्ये ब्रह्मपरतया व्याख्यास्यमानत्वात् उपनिषदं भो ब्रूहि य एतामेव ब्रह्मोपनिषदं वेद इत्यादि श्रुतिषु उपदेश्यं वेद्ये च अर्थ एव उपनिषद शब्द प्रयोग दर्शनात् उपनिषदी इत्यस्य ब्रह्मणि इति वा अर्थो ग्राह्यः। उपनिषद इति अस्य मीमांसा इत्यस्य अर्थः स्पष्टं जातम्। जी जी विद्या एव उपनिषद मोक्ष हेतु या विद्या भवति मोक्ष साधन विद्या तस्य एव लाक्षणिकया वृत्त्या लक्षणया उपनिषद इति वाच्यत्वं भवति। इति उपनिषद का गत्यो विधानाच्च और अपरः ब्रह्मोपनिषद इति ब्रह्मसूत्रे और उपनिषदं भो ब्रूहि इति श्रुतिषु अस्मिन्नेव अर्थे अर्थात ब्रह्म विद्या उपनिषद इत्यनयोः पर्यायत्वेनैव व्यवहारः भवति। विचारशास्त्रस्य हि अव्यवधानेन वेदान्तवत् व्यवधानेन ब्रह्मणि विषय इति भाष्यकारः प्रथमसूत्रव्याख्यानसमये क्वचित् उपनिषदशास्त्रं विचारणीयम् इत्यत्र ब्रह्मापि निरतिशय निःश्रेयसकरं विचारणीयम् इति उभयथा अपि सूत्रतात्पर्यं वक्ष्यति। इदानीं सूत्रस्य तात्पर्यं वक्ष्यति। अग्रे सूत्रतात्पर्यम् अग्रे निर्णीयते। एवं च इह कर्मब्रह्मरूप वेदार्थसमुदाये ब्रह्मणि मीमांसा समारभ्यत इति वाक्यस्य अर्थः। वाक्यं मनसि स्थापनीयम्। इह औपनिषदी मीमांसा समारभ्यते। जी
इति अस्य श्रीकण्ठभाष्यं। शिवार्कमणिदीपिकायाम् अस्य वाक्यस्य कोऽर्थः धर्ममीमांसाशास्त्रे कार्यपरभेदभागविचार एव वृत्तः न ब्रह्मपरभेदभागविचारः। पुरा यथा वादिना प्रतिज्ञापितं यत् ब्रह्ममीमांसायाः आरम्भः निष्प्रयोजनं, पूर्वमीमांसायामेव सर्वम् अशेष वेदस्य विचारः वर्तते। तो तन्न कर्मब्रह्मरूप वेदार्थसमुदाये अत्र अयम् आश धर्ममीमांसाशास्त्रे कार्यपरभेदभागविचार एव वृत्तः। कार्यपर नाम कर्मपर, न ब्रह्मपरवेदान्तभागविचारः तत्र नास्ति। नैयन्यस्मिन् शास्त्रे जन्मादिसूत्रमारभ्य प्रवर्तयिष्यमाणं वेदान्तविभागविचारं वा क्वचित् आहत्य कृतम् उपलभामहे। अन्यस्मिन् शास्त्रे अन्यस्मिन् शास्त्रे न्यायवैशेषिकयोग सांख्ययोगे पूर्वमीमांसायां वा न्यायशास्त्रे वा ये जन्माद्यस्य यतः इति अस्मिन् सूत्रे वर्तयिष्यमाणं वेदान्तविभागविचारं क्वचित् आहत्य कृतं तत् न उपलभामहे। तो पूर्वमीमांसायाम् आस्तां तावत् पूर्वमीमांसायाम् अशेषवेदार्थविचारः नास्ति, किन्तु सांख्ययोगे न्यायवैशेषिके दर्शने तु अस्ति एव। एवं भूतं जन्मादिसूत्रमारभ्य प्रवृत्त्यश्यमाणं वेदान्तविभागविचारं न क्वचिदाहत्य कृतम् इति उपलभामहे। न वयम् एवम् उपलभामहे न च न्याय साम्यात् तत्सिद्धिः। तत्र वर्णितेभ्यः कार्यपरवाक्यार्थनिर्णायकन्यायेभ्यः अत्र वर्णयिष्यमाणानां शुद्ध ब्रह्मपरवाक्यार्थ निर्णायक न्यायानां भिन्नत्वात् नास्ति इति मा भूत् तत्र अस्य ब्रह्म वेदान्तभागविचारम् अन्यत्र शास्त्रेषु। तो न्यायसाम्यात् तत्सिद्धिः तु स्यात् एव। तत्र वर्णितेभ्यः कार्यपरवाक्यार्थ निर्णायक न्यायेभ्यो अत्र वर्णयिष्यमाणानां सिद्धब्रह्म परवाक्यार्थ निर्णायक न्यायानां भिन्नत्वात्। तत्र कार्यपरवाक्यार्थ निर्णायक न्यायः यद्वर्तते तत्तु धर्मः भव्यः भवति। भव्यो धर्मः पुरुषव्यापारतन्त्रः, भूतं ब्रह्म पुरुषव्यापारतन्त्राभावः। तत्र वर्णयिष्यमाणानां सिद्धब्रह्मपरवाक्यार्थ निर्णायकन्यायानां भिन्नत्वात् उभयोः निर्णयः भिन्नं वर्तते। स्पष्टं जातम्? अन्यशास्त्रेषु यद्यपि तत्र विचारः वर्तते, किन्तु तत्र न्यायसाम्यान् तत्र विचारः नास्ति इति कथयति शिवार्कमणिदीपिकाकारः। तत्र न्यायः नास्ति, किन्तु तत् एवं विचारं तत्र कृतं न उपलभामहे। वेदान्तभागस्य उपनिषदां विचारः न्यायशास्त्रेऽपि नास्ति, वैशेषिकेऽपि नास्ति, योगेऽपि नास्ति, सांख्येऽपि नास्ति, पूर्वमीमांसायां तु नास्ति एव। पूर्वमीमांसायां मन्ये क्वचित् क्वापि एकमपि सूत्रं नास्ति इति जैमिनिः उत्तरमीमांसायां जैमिनिसूत्राणि उदाहृतानि सन्ति। किन्तु अन्यत्र शास्त्रेषु तन्न न उपलभामहे और न्यायसाम्यात् अपि तत्सिद्धिर्न भवति। तत्र वर्णितेभ्यः ये तु जातं कार्यपरवाक्यार्थनिर्णायकन्यायेभ्यो अत्र वर्णयिष्यमाणानां सिद्धब्रह्मपरवाक्यार्थनिर्णायक न्यायानां भिन्नत्वात्। ब्रह्मसिद्ध अत्र अस्माकं भाष्ये
सिद्ध ब्रह्म पर वाक्यार्थ निर्णय। अत्र सिद्ध ब्रह्म नाम भूतं ब्रह्म, तत्र कार्य पर वाक्यार्थ निर्णयः जी भवति भव्यो हि धर्मः। भव्यः धर्मः तस्य निर्णायक न्यायेभ्यः भूत ब्रह्म यद्वा सिद्ध ब्रह्म पर वाक्यार्थ निर्णायक न्यायानां भिन्नता वर्तते, अतैव भेदः। इदानीं वादी प्रत्याक्षेपति ननु कृत्स्न वेदार्थ विवक्षा रूप हेतु साधारण्यात् वेदांतार्थ निर्णयोपयोगी न्याय ग्रथनम् अपि तत्र कृतमेव इति यदा कथंचित् उपपादनीयम् इति चेत् न। कृष्णवेदार्थ विवक्षा तत्र वर्तते, यत्र वादिना स्वपक्षः पुनः उपस्थाप्यते यत् पूर्वमीमांसायां वेदार्थ कृत्स्नवे सम्पूर्णं वेदार्थः तस्मिन् निहितं पूर्वमेव निहितं। वेदार्थ विवक्षा रूप हेतु साधारण्यात् वेदांतवाद वाक्यार्थ निरूपी निर्णयोपयोगी न्यायग्रथनम् अपि तत्र कृतमेव। अत्र ये देहली दीप न्याये एक मुंडके वर्तते, अथ पराया तदक्षरमधिगम्यते। अपरा विद्या भवति ऋग्यजु साम अथर्व इत्यादि, परा यया तदक्षरमधिगम्यते। मुंडकोपनिषद अथर्ववेदस्य उपनिषद वर्तते, अत्र अथर्ववेदस्य उपनिषदः अपि वर्तते, तत्र मुंडकोपनिषद ब्रह्मविद्यापरा अपि वर्तते। तो एवं देहली दीप न्यायेन काकाक्षी न्यायेन वा अत्र परब्रह्मपरा अपि वर्तते और वेदस्य अपराः भवति। अपरा विद्या वेदार्थ विषय, परा विद्या वेद विषय, कर्म कर्म उपास्ति ज्ञान इति आहत्य भवति परा विद्या, और केवलं ब्रह्मपरा भवति अपरा विद्या, केवलं ब्रह्मपरा भवति परा विद्या। परा या तदक्षरम् अधिगम्यते। अपरा विद्या ननु अच्छा, तो तत्र कृतमेव इति यथा कथंचित् उपपादनीयम् इति। पूर्वमीमांसायां कृष्णवेदार्थः विचारिता एव, तो यथा कथंचित् तथैव सर्वम् उपपादनीयं। ब्रह्मजिज्ञासा अपि कर्मभागपरः अपि कर्मपर वाक्यार्थस्य निर्णयः और सिद्ध ब्रह्म वाक्यार्थ निर्णयः अपि पूर्वमीमांसायां पूर्वमेव वर्तते। तो इति चेत् न तन्न कथं वेदाध्ययनानन्तर्यं वेदाध्ययनानन्तरं तदध्ययनादेव कारकहेतोर्वेदस्य विवक्षार्थत्वात् वेदस्य विवक्षार्थत्वात् ज्ञापकहेतोर्वा सर्वैरपि अधीतवेदैः धर्मविचारः कर्तव्य इति धर्मजिज्ञासासूत्रेण प्रतिज्ञायते। तत्र अथातो धर्मजिज्ञासा इत्यस्मिन् धर्मजिज्ञासासूत्रे सूत्रेण किं ज्ञायते यत् वेदाध्ययनानन्तरं वेदम् अधीत्य तदनन्तरं तद् अध्ययनादेव वेदानाम् अध्ययनात् एव तत्र वेदाध्ययनं कारकहेतुः कारकहेतोर्वेदस्य वेदाध्ययनादेव तस्य कारकहेतोर्विवक्षितत्वात् ज्ञापकहेतोर्वा तत्र वेदस्य कारकहेतु वेदाध्ययनस्य कारकहेतुः और ज्ञापकहेतुः, तो उभयोः सर्वैरपि अधीतवेदैः धर्मविचारः कर्तव्यः। वेदाध्ययनानन्तरं सर्वेभ्यः धर्मविचारः करणीयम् इति। धर्मविचारः करणीयम् इति किं वर्तते, धर्मविचारः करणीयम् इति इति धर्मजिज्ञासासूत्रेण प्रतिज्ञायते। वादिना यत् पृष्टं यत् पूर्वमीमांसा धर्ममीमांसया एव सम्पूर्णं कृष्णं वेदार्थः विवक्षितं भवति कथ्यते। वेदाध्ययनानन्तरं केवलं धर्मस्य जिज्ञासा एव अत्र अभिप्रेतं, न तु ब्रह्मजिज्ञासा। वेदान्तेषु इव ब्रह्मजिज्ञासा तत्र नास्ति। न तु तत्शास्त्रप्रणेत्र इव सकलवेदार्थविचारोपयोगी न्यायग्रथनं कर्तव्यम्। तो सकलवेदार्थविचारोपयोगी यद् न्यायग्रथनं भवति तत् शास्त्रप्रणेत्रा एव तत्सर्वं
न कृतं। ततश्च यदि नाम हेतु साधारण्यात् नाम हेतु मीमांसा पूजित विचार इति सामान्यात् सर्वैर एव अप्यधीत वेदैः कर्मभाग विचारवत् ब्रह्मभाग विचारोऽपि कर्तव्य इति सिद्ध्येत। जी ततश्च तथापि तावता कार्यपरवेदं वेदमात्र विचारोपयोगी न्यायग्रथनपरशास्त्रचिकीर्षया तत्र प्रेक्षावतां प्रवृत्त्यर्थं तत्प्रमेय धर्मविचारकर्तव्यतां प्रति जानानेनैव प्रतिजानानेनैव ब्रह्मभागपर ब्रह्मपरभागविचारोपयोगी न्यायग्रथनमपि कर्तव्यम् इति न सिद्ध्यति। जी तत्र प्रेक्षावतां प्रवृत्त्यर्थं तत्प्रमेय धर्मविचार कर्तव्यतां प्रति जानानेनैव जानानः ब्रह्म परभागविचारोपयोगी न्यायग्रथनमपि कर्तव्यम् इति न सिद्ध्यति। न खलु वैद्यशास्त्रं ये अस्य पुनः अवलोकनम् अपेक्षते। ततश्च यदि नाम हेतु साधारण्यात् सर्वैरप्यपि अधीतवेदैः कर्मभागविचारवत् ब्रह्मभागविचारोऽपि कर्तव्य इति सिद्ध्येत् चेत् वेदान् अधीत्य कर्मभागविचारः धर्मजिज्ञासा क्रियते तद्वत् ब्रह्मजिज्ञासा अपि कर्तव्य करणीयम् इति सिद्ध्येत। तथापि तावता कार्यपर वेदमात्र विचारोपयोगी न्यायग्रथनपर शास्त्रचिकीर्षया तत्र प्रेक्षावतां प्रवृत्त्यर्थं तत्प्रमेय धर्मविचार कर्तव्यतां प्रति जानानेनैव ब्रह्मपर भाग विचारोपयोगी न्यायग्रथनमपि कर्तव्यम् इति न सिद्ध्यति। जी न खलु वैद्यकशास्त्रं चिकीर्षता तत्र प्रेक्षावत् प्रवृत्त्यर्थं तत्प्रमेय औषधसेवनं रोगिभिरवश्यं कर्तव्यम् इति प्रतिजानेनैव जन्मान्तरकृतं पापं व्याधिरूपेण बाधते। ये जी वैद्यशास्त्रं चिकीर्षता वैद्यकं ये जी चिकित्सां कुर्वतां प्रेक्षावत् प्रवृत्त्यर्थं तत्प्रमेय वैद्यादि वैद्यशास्त्रस्य प्रमेयं यत् भवति औषधादिसेवनं तत्र रोगिभिः अवश्य कर्तव्यं प्रति जानानेव रोगिणा औषधिसेवनं अवश्यमेव कर्तव्यं। तो तत्र जानानेनैव जन्मान्तरकृतं पापं व्याधिरूपेण बाधते न बाधते जी इत्यर्थः। तत्र शान्तिरौषधैर्दानैर्जपहोमार्चनादिभिः इत्यौषधदानजपादीनां रोगशान्तिकरणकरत्वं हेतुतया उपन्यस्तम् इति हेतुसाधारणात् साधारण्यात् रोगिभिरौषधसेवन दानादिकम् अपि कर्तव्यम् इति सिद्धौ अपि तेनैव वैद्यशास्त्रकृता कर्मविपाकशास्त्रनिरूपणीय रोगनिवृत्त्यर्थदाननिरूपणम् अपि कर्तव्यम् इति सिद्ध्यति। जी अर्थात न सिद्ध्यति। ये न पुरा यत् नकारः तेन सर्वं सिद्ध्यति। यथा वैद्यकशास्त्रे तस्य वैद्यशास्त्रे तत् निदानानन्तरं रोगिभिः औषधसेवनम् अवश्यमेव कर्तव्यम्। तो इति यः जानाति अवश्यं कर्तम् इति प्रतिजानानेनैव जन्मान्तरकृतं पापं व्याधिरूपेण बाधते। तस्य शान्तिः रोगस्य शान्तिः औषधि दान जप होम अर्चनादिभिः शक्यते आदिकम् अपि कर्तव्यम् इति सिद्धौ अपि तेन केवलं ज्ञानेनैव तत्र न भवति रोगनिवृत्तिः भवति वा? औषधेन भवति दान जप होम अर्चनादिभिः इति हेतुतया उपन्यस्तम् इति हेतुसाधारण्यात् रोगिभिः औषधसेवन सेवनवत् दानादिकम् अपि कर्तव्यम् इति सिद्धौ अपि तेनैव वैद्यशास्त्रकृता कर्मविपाकशास्त्रनिरूपणीय रोगनिवृत्त्यर्थदानादि निरूपणमपि कर्तव्यम् इति सिद्ध्यति। तेनैव वैद्यशास्त्रेपि कर्मविपाक रोगः कुतस्मात् आगतः तद् कुनखी भवति श्यावदन्तः भवति पिशुनः चौरः कुनखी भवति खल्वाटः निन्दकः भवति। तो एवं लक्षणैः कस्य रोगस्य केनचित् लिखितम् आसीत् एकं
एक वैद्याः सन्ति, कमलेश बेंजवाल महाभागा, तेभ्यः धर्मसंघ अत्र धर्मसम्राट् पत्रिकायां विस्तीर्णं लेखं प्रस्तुतं। तस्मिन् रोग औषधिसेवनं, कर्मविपाकशास्त्रं, तो सर्वम् आहत्य रोगनिवृत्तिं दानादि और पूजा जप होम इत्यादीनां सर्वेषां रोगनिवृत्तौ किं भवति, समर्पकत्वं भवति। न वा जी पर्वते वन्यर्थं प्रविवर्त्सता यत्र रोगी यत्र वह्निसत्त्वपरिज्ञानं परामृष्टं धूमलिंगं मन्यत्रापि क्वचित् दृष्टम् आसीत् इति वा एतावता तत्रापि वह्नि अनुमिति इत्युदये प्रवर्तितव्यम् इति सिद्ध्यति। पर्वते वन्यर्थं प्रतिवर्त्सता, ये पर्वतात् वह्निं, ये वन्यानयनं वह्निम् आनेतुं यः आनेतुम् इच्छति पर्वतात्, तत्र वह्निमान् पर्वत जी वह्निसत्त्वपरिज्ञानार्थं यद् धूमलिङ्गादिकं परामृष्टं, धूम्रादिलिङ्गैः जी वह्निमान् पर्वतः इति यद् अनुमानं भवति तत् क्वचित् जी दृष्टम् आसीत् इत्येतौ। पुरा क्वचित् धूम यत्र यत्र धूम तत्र तत्र वह्निः इति जी धूमदर्शनेन वह्नेरनुमानम् इति कृते सति सः क्वचित् दृष्टमासीत् इति एतावता तत्रापि वह्नि अनुमिति उदयेपि प्रवर्तितव्यम् इति सिद्ध्यति। जी धूम्रलिङ्गं मन्यत्रापि क्वचित् दृष्टं, तत्र वह्नि अनुमिति उदयेपि प्रवर्तितव्यम् इति सिद्ध्यति। पर्वते वन्यर्थं यः पर्वतात् वह्निम् आनयितुं गतः, ये वन्यानयने नव्यन्याये अनुमानस्य प्रत्यक्षे समर्पकत्वं भवति। प्राचीने न्याये अनुमानं प्रत्यक्ष सामग्री प्रत्यक्षम् अनुमानस्य सामग्री मात्रं भवति। जी तत्र नैयायिकानां पक्षे पर्वतात् वह्निम् आनेतुं यः प्रस्थितः स धूम्रादिलिङ्गान् दृष्ट्वा परामृष्टं तत्र वह्नि अनुमितेरुदयेपि प्रवर्तितव्यम् इति सिद्ध्यति। तत्रापि वह्नि अनुमित्युदयेपि प्रवर्तितव्यम् इति सिद्ध्यति। तन्न सिद्ध्यति तत्र क्वचित् तडागादो महानसादो अतिव्याप्तिदर्शनात् किंच हेतुसाधारण्यमात्रेण अवश्यकर्तव्या अग्निहोत्रादि अनुष्ठानोपयोगी सौत्र प्रतिज्ञा विषय धर्मविचारवत् अतथा भूत ब्रह्मविचारेपि प्रवर्तितव्यम् इति एतदेव न सिद्ध्यति। तत्र जी वह्नि अनुमान इष्यते उदये जातेपि तत्र वह्न्यर्थं तत्र गन्तव्यम् इति तन्न सिद्ध्यति। किन्तु हेतुसाधारण्यमात्रेण अवश्यकर्तव्य अग्निहोत्र आरः किम् अग्निहोत्रं किं वर्तते जुहुयात्, अग्निहोत्रस्य अवश्यकर्तव्यता भवति। जी अग्निहोत्रादि अनुष्ठानोपयोगी यत्र सौत्र सूत्र प्रतिज्ञा विषय धर्मविचारवत्, सूत्रे यत् प्रतिज्ञा भवति यज्ञादिरेव धर्मः यत् प्रोक्तं तत्र प्रतिज्ञा विषय धर्मविचारवत् अतथा भूत। तत्र सूत्रे प्रतिज्ञा भवति यथा तु धर्मजिज्ञासा, तत्र धर्मः धर्मलक्षणानि उक्तानि यज्ञादिरेव धर्मः इत्यादिवत् तद्वत् ब्रह्मविचारोपयोगी न्यायग्रथनम् अपि ब्रह्मविचारेपि तद्वत् विचारेपि धर्मविचारः विचारवद् अतथा भूत ब्रह्मविचारेपि प्रवर्तितव्यम् इति एतदेव न सिद्ध्यति। जी अर्थात् धर्मविचारस्य भिन्नं भवति ब्रह्मविचारः। तत्र सौत्र प्रतिज्ञा यद् भवति तद्वत् ब्रह्मविचारेपि प्रवर्तितव्यम् इति एतदेव न सिद्ध्यति। स्पष्टम्?
जी जी कुतो धर्ममीमांसा सूत्रकृता कृत एव ब्रह्मविचारोपयोगी न्यायग्रथनम् अपि कर्तव्यम् इति सिद्धिप्रत्याशा। कुतः धर्ममीमांसा सूत्रकृता एव ब्रह्मविचारोपयोगी न्यायग्रथनम् अपि कर्तव्यम् इति सिद्धिप्रत्याशा। वस्तुतस्तु धर्ममीमांसा सूत्रकृता कृता कृत एव ब्रह्मविचारोपयोगिनी योगी न्यायग्रथनम् अपि कर्तव्यम् इति सिद्धिप्रत्याशा। कुतः न कुतोपि वस्तुतस्तु धर्मजिज्ञासा सूत्रगतस्य अतः शब्दस्य ज्ञापकहेतु अपरत्वेपि ज्ञापकहेतुपरत्वेपि ज्ञापकहेतुपरत्वे धर्मस्य विचार्यत्वं साध्यं प्रतिवेदस्य विवक्षितार्थत्वं साधकहेतुत्वेन नोपन्यस्यते। धर्मजिज्ञासा जी सूत्रगत अतः शब्दस्य हेतुपरत्वे अतः नामत्र कृत्स्नवेदाध्ययनानन्तरं कृत्स्नवेदा वेदविचारः अत्र यत् अतः पदस्य अर्थः यत् कृतं तस्य जी ज्ञापकहेतुपरत्वेपि धर्मस्य विचार्यत्वं साध्यं प्रति वेदस्य विवक्षितार्थत्वं साधकहेतुत्वेन नोपन्यस्यते। अत्र साध्यं धर्मस्य विचार्यत्वं साधकः जी वेदस्य विवक्षित अतः शब्दस्य ज्ञापकहेतुपर विवक्षितार्थत्वं साधकहेतुत्वं जी तत् साधकहेतुत्वेन न लभ्यते। वेदस्य विवक्षितार्थत्वं साधकहेतुत्वेन नौपन्यस्यते। यो विवक्षितार्थः सोऽधीतवेदा वेदकर्तव्यार्थविचार विवक्षितार्थः सः अधीतवेदकर्तव्य अर्थविचार इति सामान्यव्याप्तौ असत्शास्त्रादिषु व्यभिचारात्। ये जी असत्शास्त्रेषु सन्ति ते अनधीतवेदाः भवन्ति। ये विवक्षितार्थः अधीतवेदस्य कर्तव्यता यद्विवार्थ ये भवति ब्राह्मणेन निष्कारणो षडङ्गो वेदो अध्येयो ज्ञेयश्च। अध्येयः अध्ययनं तदनन्तरम् अर्थः भवति विचारः अर्थविचारः। तो तत् सामान्यव्याप्तौ असत्शास्त्रादिषु व्यभिचारात्। असत्शास्त्रेषु वेदाध्ययनम् अनावश्यकं। यो वेदो विवक्षितार्थ इति जी विशेषणे व्याप्तिग्रहस्थानाभावात्। तो यो वेदो विवक्षितार्थः वेदो विवक्षितार्थः इति विशेषणे व्याप्तिग्रहस्य स्थानस्य तत्र अभावः भवति। व्याप्तिग्रहस्थानं जी ये यत्र असत्शास्त्रादिषु कापालिकबौद्धादिशास्त्रादिषु तस्य व्यभिचारः। जी किन्तु साङ्गवेदाध्ययनवताम् आपात प्रतिपन्नधर्मनिर्णयार्थम् अग्निहोत्रादिवाक्यार्थविचारं चिकीर्षतां विषनिरहरणादिवत् विषनिरहरणादिमन्त्रवत् तत्रापि अविवक्षितार्थत्वशङ्कया विचारप्रवृत्तिप्रतिबन्धकप्रसक्तौ तन्निरासार्थत्वेन उच्यते। तो एतावता ये साङ्गवेदाध्ययस्य वेदस्य कर्तव्यार्थविचारः अस्मिन् वाक्ये मीमांसितम्। अग्रे किन्तु जी साङ्गवेदाध्ययनवताम् आपात प्रतिपन्नधर्मनिर्णयार्थम् अग्निहोत्रादिवाक्यविचारं चिकीर्षतां विषनिरहरणादिमन्त्रवत् ये गारुडादिमन्त्रवत् तत्रापि अविवक्षितार्थत्वशङ्कया। विषनिरहरणादिमन्त्रेषु तत्र विवक्षितार्थः न भवति। विचारप्रवृत्ति प्रतिबन्धकप्रसक्तौ विचारे प्रवृत्ते विचारे प्रवर्तके विचारप्रवृत्तौ ये प्रतिबन्धाः सन्ति तेषां प्रसक्तौ तन्निरासार्थत्वेन उच्यते। विषनिरहरणमन्त्रवत् धर्मनिर्णायकम् अग्निहोत्रवाक्यार्थे विचारं तन्निरासार्थत्वेन उच्यते। बाधकनिरासार्थं
जी। बाधकनिरासार्थं च विवक्षितार्थत्वं ब्रह्मभागसाधारण्येन उपपादनीयम्। तो यत् विचारप्रवृत्ति इत्यस्मिन् ये प्रतिबन्धकाः सन्ति, प्रतिबन्धकाः प्रतिबन्धकाः तेषां निरासार्थत्वेन ये भवति किं वाक्यार्थविचारः, अग्निहोत्रादिवाक्यार्थविचारः। बाधकनिरासार्थं च विवक्षितार्थत्वं ब्रह्मभागसाधारण्येन उपपादनीयम्। तस्य विचारप्रवृत्तिबाधकानां निरासार्थं विवक्षितार्थत्वं ब्रह्मपरभागसाधारण्येन उपपादनीयम्। इदानीं ये न्यायः उभयोः धर्ममीमांसा ये ब्रह्मविचारोपयोगिन्यायग्रथनम् और कर्म विचारोपयोगिन्यायग्रथनम् इत्यनयोः कः भेदः इति एतावता मीमांसितम्। अन्यथा हि तद्वत् कर्मभागपरो अपि विवक्षितार्थो अस्तु इति शंका स्यात्। अन्यथा ये कर्मभागपरः अपि यथा अविवक्षितार्थः कर्मभागपरः तद्वत् ब्रह्मभागपरः यत् वाक्यार्थविचारः अविवक्षितार्थः तद्वत् कर्मभागेऽपि अविवक्षितार्थः इति शंका भविष्यति। कृत्स्नस्वाध्यायाध्ययनानन्तर्यं च वक्तव्यम्। तत्र किं प्राप्तं? कृत्स्नस्वाध्यायाध्ययनान् आनन्तर्यं च वक्तव्यम्। अथ शब्दस्य आनन्तर्यार्थत्वं किं? स्वाध्यायानन्तर्यम्। कृत्स्नम् इति पदेन साङ्गवेदस्य अध्ययनान् स्वचिकीर्षितशास्त्रे प्रेक्षावतां प्रवृत्त्यर्थं कर्तव्यत्वेन प्रतिज्ञायमाने धर्मविचारे प्रयोजकतया अपेक्षितत्वे अपि अध्ययनविधेः कृत्स्नस्वाध्यायविषयत्वेन तदेकदेशमधीत्य उपरन्तुम् अशक्यत्वात्। तो कृत्स्नस्वाध्यायानन्तर्यं किम्? एकदेशे यद् उपाध्यायादीनाम् एक अध्यायमात्रमेव तावत् पठ्यते, किं तेषाम् अत्र निर्वाहः नास्ति। स्वचिकीर्षितशास्त्रे प्रेक्षावतां प्रवृत्त्यर्थं कर्तव्यत्वेन प्रतिज्ञायमाने धर्मविचारे प्रयोजकतया कार्यपरवेदाध्ययनमात्रस्य अपेक्षितत्वेऽपि अध्ययनविधेः कृत्स्नस्वाध्यायविषयत्वेन। तो अध्ययनविधिः ये असमन्तात् वेदाध्ययनं कृत्वा, अर्थात् उपनयनप्रभृतिः वेदारंभ प्रवृत्तिः और किं भवति स्नान यावत् तस्य समावर्तनं न भवति तावत्पर्यन्तं कृत्स्नस्वाध्यायविषयत्वेन तदेकदेशम् अधीत्य उपरन्तुं, तत् केवलम् एकदेशमात्रम् अधीत्य ये उपरताः सन्ति तो तेषाम् अत्र वाक्यार्थे तेषां प्रवृत्तिर्न भविष्यति। जी। तो एतावता अनेन स्वपक्षं स्थापितं। ननु महाभूत अथातः शब्दार्थ पर्यालोचनया धर्ममीमांसाशास्त्रे ब्रह्म परवाक्यविचारोऽपि वृत्त इत्यवगमः धर्मजिज्ञासा कर्तव्या इति प्रतिज्ञा एव तदवगमः स्यात्। तो अतः शब्दस्य पर्यालोचनया अथ अनन्तर्यम् अतः कृष्ण साङ्गवेदस्य अध्ययनानन्तरम्। तो अत्र अतः शब्दस्य पर्यालोचनया धर्ममीमांसाशास्त्रे ब्रह्मवाक्यविचारोऽपि वृत्त इत्यवगमः माभूत्। किन्तु धर्मजिज्ञासायाः अनन्तरं कर्तव्य
इति कर्तव्या इति यद्वर्तते प्रतिज्ञा, तथा तो धर्मजिज्ञासा अस्य अग्रे कर्तव्या इति पदस्य अध्याहारः क्रियते। वाक्यशेषः इति यथा भवति, धर्मजिज्ञासा कर्तव्या इति प्रतिज्ञया एव तदगमः स्यात्, धर्मशब्दस्य कर्मब्रह्मोभयसाधारणत्वात्। धर्मः यद् अस्माकं भाष्यकारेण भगवता किं लिखितं, द्विविधो हि वैदिको धर्मः, प्रवृत्तिलक्षणः निवृत्तिलक्षणश्च। जी समरीच्यादीन् सृष्ट्वा प्रजापतीन् सृष्ट्वा अग्रे प्रवृत्तिलक्षणं धर्मं ग्राहयामास वेदोक्तं, तदनन्तरं सनकादीन् निवृत्तिलक्षणं धर्मं ग्राहयामास। अर्थात् निवृत्तिलक्षणमपि प्रवृत्तिलक्षणमपि, प्रवृत्तिलक्षणं कर्ममीमांसाभागः, निवृत्तिलक्षणं ब्रह्ममीमांसापरः, उभयोः वैदिकत्वं यावत्तु सामान्यं। तो अनेन धर्मजिज्ञासा कर्तव्या इति प्रतिज्ञा एव तदगमः माभूत्, धर्मशब्दस्य कर्मब्रह्मोभयसाधारणत्वात्। प्रवृत्तिलक्षणं धर्मः, निवृत्तिलक्षणः धर्मः, प्रवृत्तिलक्षणः धर्मः, धर्म इति यावत्तु सामान्यं। जी तथा ही धर्मशब्दो न यागादिजन्या अपूर्ववाची, किन्तु यागादि कर्मवाची। अत्र धर्मशब्देन यागादिभिः यज्ञादिरेव धर्मः इत्यत्र धर्मशब्दः यागादिभिः यत् अपूर्वं यत् जन्यते तत्परः धर्मः नास्ति, किन्तु कर्मवाची एव, यागादि कर्म एव यज्ञादिरेव धर्म इति मीमांसायां वर्तते न वा? यज्ञादिरेव धर्म। जी कर्मशब्दः धर्मशब्दः यद्यपि यागादिजन्य अपूर्ववाची नास्ति, अपूर्ववाची यागादिकर्मवाची धर्मशब्दः अपूर्वम् अजानतामपि महात्मायम् उपसर्पणीयो धर्मं चरतीति यागादिकम् अनुतिष्ठन्तं दृष्ट्वा व्यवहार दर्शनात्। तो अपूर्वं ये न जानन्ति इति धर्म अपूर्वम् अजानतामपि ये महात्मा अयम् उपसर्पणीयो धर्मं चरति, यत् असौ महात्मा धर्मं चरति इति कश्चित् महात्मा यज्ञादिकं करोति, न ज्ञायते। कश्चित् भक्ताः साधारणः प्राकृतः लौकिकः वा तत्र गत्वा अनेन धर्मेण अनेन धर्माचरणेन सुकृतं जन्यते, पुण्यं भवति, अदृष्टं भवति स अदृष्टं भवति, यद्वा अपूर्वं जन्यते स तदपूर्वं कालान्तरे फलं प्रयच्छति, फले परिणमति, फलं प्रयच्छति। तो तद्वत् कश्चित् ग्रामीणः लौकिकः कस्मैचित् महात्मानं ऋषिं वा यज्ञं कुर्वाणः दृष्ट्वा असौ धर्मं चरति इत्येव तस्य व्यवहारः भवति। जी महात्मा अग्नौ वह्नौ आहुतिः प्रास्यन् अवलोक्यते केनचित् ग्रामीणेन, तस्य मनसि एवमेव स्फुरति यत् असौ धर्मं चरति, पुण्यं करोति। अनेन धर्मेण सुकृतेन अपूर्वं जन्यते, तस्य अपूर्वस्य नाम धर्म इति लौकिकानामपि प्रमा न भवति। लोके धर्मिष्ठं प्रजा उपसर्पन्ति इति श्रुतौ अपि तथैव लोकव्यवहारस्य अनुवाददर्शनात्। तो वेदे यत् लिखितं लोके धर्मिष्ठं प्रजा उपसर्पन्ति इति, ये धर्मिष्ठम्, अत्र धर्मिष्ठं पदं किं भवति? यज्ञादिपर एव। आदि इति पदेन अपि तत्र बहूनां निर्देशः नित्यनैमित्तिक काम्य इत्यादीनाम् अपि धर्म इत्यस्मिन् अन्तर्भावः कृतं केषाञ्चित् मीमांसकानां मते, किन्तु लोके धर्मिष्ठं प्रजा उपसर्पन्ति इति श्रुतौ अपि तथैव लोकव्यता, लोकव्यवहारे कश्चित् पंडितः महात्मा, सौ महात्मा महान् आत्मा धर्मम् आचरति इति यज्ञादौ
आहुतिं ददन् कस्मैचित् आहुतिं प्रयच्छन् कस्मैचित् दृष्ट्वा असौ पुण्यं करोति धर्ममाचरति इत्येव लौकिकानां प्रमा भवति। तद्वत् लोकेपि लोके धर्मिष्ठं प्रजा उपसर्पन्ति इति श्रुतौ अपि तथैव व्यवहारस्य एव अत्र अनुवाददर्शनात्। ये शास्त्रार्थस्य यद्यपि लोके श्रुतौ वेदे लोकव्यवहारस्य अनुवादः यद्यपि नास्ति शास्त्रमर्यादा, तथापि ये अप्पय्यदीक्षितेन अत्र लिखितं वेदे यद् भवति तद् लोके दृष्टुं लोकव्यवहारेपि दृष्ट्वा कश्चित् मर्यादितुं शक्यते। लोके यत् भवति तत् श्रुतौ तद्व्यवहारः श्रुतौ सव्यवहारः न प्रमाणीक्रियते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् इति श्रुतौ यज्ञे धर्मशब्दात् यागादिषु च न धर्मत्वजातिरेकानुगता अस्ति। यज्ञे धर्मशब्दस्य प्रयोगात् यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्। अस्मिन् मन्त्रे धर्माणि इति पदेन धर्मः यज्ञपरः, यागादिषु च न धर्मत्वजातिरेकानुगता। यागादिषु धर्मत्वजातिरेकानुगता न भवति। देवतामुद्दिश्य द्रव्यत्यागः भवति यागः, देवतामुद्दिश्य वह्नौ द्रव्यत्यागः भवति यज्ञः। सा या तस्य प्रवृत्तिनिमित्तं स्यात्, किन्तु ध्रियः प्रीतिवाचिनो धातोः इदानीं धर्म इत्यस्य या तस्य प्रवृत्तिनिमित्तं स्यात्। धर्मत्वजातिः यागादिषु तन्नास्ति, केवलं यज्ञपदे धर्मशब्दस्य प्रयोगः भवति। और ध्रिय इति ध्रियशब्दोः प्रीतिवाचिनो धातोः। ध्रियशब्दः प्रीत्यर्थम् अपि भवति कस्मिंश्चित् गणे। इति धातोः आर्तिस्तुषु हुसिरीधृक्षु शुभाया वा पदियक्षिणीभ्यो मन इति सूत्रेण साधनार्थे मन प्रत्यये सति निष्पन्नो धर्मशब्दः। एता अद्य धर्मशब्दस्य अनया दृष्ट्या धर्मशब्दस्य व्युत्पत्तिः एवं भवति। ध्रियः प्रीतिवाचिनो ध्रिय धातुः प्रीतिवाची, तस्मिन् आर्तिस्तुषु हुस्रीधृक्षि क्षोभाया वा यदि यक्षिणीभ्यो मन इति सूत्रेण मन प्रत्यये कृते सति धर्मशब्दः निष्पद्यते। श्रेयस्साधनत्वं योगेन समर्पयन् भोजनादिषु प्रयोगाभावाद् अलौकिक श्रेयस्साधनवाच्यो योगरूढ्या पर्यवस्यति। योगरूढ्या ये श्रेयस्साधनवाचकः भवति धर्म इति पदम्। इतः परं श्वः अध्यक्ष्यामः। जी। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। प्रणम्यन्ते स्वामी। भवतां स्वास्थ्यं समीचीनं न प्रतीयते? समीचीनं वर्तते। ज्वरः तु नास्ति? इदानीं ज्वरं नास्ति, परन्तु रात्रौ आगतः। भवताम् अत्यधिकं वेक्सिनेशन् जातं किम्? वेक्सिनेशन् न जातं। तत् करणीयं भवतां ग्रामे सोलन् इति स्थाने गत्वा
अस्य टीका इति तु अनिवार्य 6 सप्ताहानन्तरम् एव भविष्यति। तो यथा शीघ्रं क्रियते। और रात्रौ किं कासः भवति, छिक्का कास इत्यादिकं, ज्वरः वा आयाति? छिक्काकासः न भवति, परन्तु हृदयगति अच्छा अच्छा अच्छा। किञ्चित् द्रुततरा प्रतीयते, परन्तु समीचीनम्, इदानीं समीचीनम् अस्ति। शोभनं भविष्यति। कासः छिक्का इत्यादिकं नास्ति, नास्ति, ज्वरः अपि नास्ति, तर्हि तु किञ्चित्। ज्वरोऽपि नास्ति। जी, अच्छा, नारायण। नमो नारायण।